वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। आज अनंत चतुर्दशी है। आज के दिन अगर हम श्री गजानन का अथर्व शीर्षक का 5 बार पाठ करेंगे तो श्री गजानन हम पर अवश्य ही प्रसन्न होंगे। आइए तो श्री गजानन का अथर्व शीर्षक का 5 बार पाठ करते हैं। ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवजोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मय त्वम् आनन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं तत्तष्टिष्ठति सर्वं जगदिदं त्वयि लेमेषति सर्वं जगदिदं त्वयि प्रत्येति। त्वं भुविलापो निलो निलो नवः त्वं चक्वायुवात्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरो गणादिपूर्वमुच्चार्य वर्णानि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुसितं तारेण ऋतं एकत्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संविता संधिः सैषा गणेश विद्या गणक ऋषिः निचरुद् गायत्री छन्दः गणपतिर्देवता। ओम गण गणपतये नमः। ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्। नंबर 2। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवजोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मय त्वम् आनन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं तत्तष्टिष्ठति सर्वं जगदिदं त्वयि लेमेषति सर्वं जगदिदं त्वयि प्रत्येति। तं भूविलापो निलो निलो नवः त्वं चक्वायुवात्पदानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं। त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरो गणादिपूर्वमुच्चार्य वर्णानि तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुसितं तारेण ऋतं एकत्वमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संविता संधिः सैषा गणेश विद्या गणक ऋषिः निचरुद् गायत्री छन्द गणपतिर्देवता। ओम गण गणपतये नमः। एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ति प्रचोदयात्। नंबर 3। ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि
त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तार्थ अवपुरस्तार्थ अवोत्तरात्तार्थ अवदक्षिणात्तार्थ अवजोडभातार्थ अवाधरात्तार्थ सर्वतो मां पाहि पाहि समतात् त्वं वाङ्मयस्त्वं चिन्मयत्वम् आनन्दमयस्त्वं ब्रह्ममयस्त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तष्टिष्ठति सर्वं जगदिदं तैलेमीष्यति सर्वं जगदिदं त्वयि प्रत्येति तं भूविलापो नीलो नीलो नभः तं चक्वारिवार्पणानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरो गणादिपूर्वमुच्चार्य वर्णानि तदनन्तरम् अनुस्वार परतरः अर्धेन्दुसितं तारेण रुद्धम् एकत्वं मनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संविता सन्धिः सैषा गणेशविद्या गणको ऋषिः निश्रुत गायत्री छन्द गणपतिर्देवता ओम गण गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। नंबर 4 ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवजोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयत्वम् आनन्दमयस्त्वं ब्रह्ममय त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तष्टिष्ठति सर्वं जगदिदं त्वयि लेमीष्यति सर्वं जगदिदं त्वयि प्रत्येति तं भूविलापो नीलो नीलो नभः तं चक्वारिवार्पणानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवस्वरो गणादिपूर्वमुच्चार्य वर्णानि तदनन्तरम् अनुस्वार परतरः अर्धेन्दुसितं तारेण रुद्धम् एकत्वं मनुष्यरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संविता सन्धिः सैषा गणेशविद्या गणक ऋषि निश्रुत गायत्री छन्द गणपतिर्देवता ओम गण गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। नंबर 5 ओम नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवजोर्ध्वात्तात् अवाधरात्तात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मयस्त्वं चिन्मयत्वम् आनन्दमयस्त्वं ब्रह्ममयत्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तष्टिष्ठति सर्वं जगदिदं त्वयि लेमीष्यति सर्वं जगदिदं त्वयि प्रत्येति तं भूविलापो नीलो नीलो नभः त्वं चक्वारिवार्पणानि त्वं गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णुस्तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं
ब्रह्मभूर्भुवस्वरो गणाधिपूर्वमुच्चार्य वर्णानि तदनन्तरम् अनुस्वार परतरार्धेन्दुसितं तारेण रुद्धम् एकत्वम् अनुस्वरूपं गकार पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वार चान्त्यरूपं बिन्दुरुत्तररूपं नादसन्धानं संविता सन्धिः सैषा गणेश विद्या गणक ऋषिः निचरुत् गायत्री छन्द गणपतिर्देवता ओम गण गणपतये नमः एकदन्ताय विद्महि वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पार्श्वं कुशधारिणं गदं च वरदं हस्ते बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारमच्युतम् आविर्भूतं च सृष्टादौ प्रकृतेः पुरुषात् परम् एवं ध्यायत्यो नित्यं स योगी योगिनां वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते सुलम्बोदराय कदन्ताय विघ्ननाशिनी शिवसुताय श्रीवरदमूर्तये नमः। ओम एकदन्ताय विद्महि वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् ओम एकदन्ताय विद्महि वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। श्री गणेशाय नमः। जरूर आप ये 5 बार किया हुआ अथर्व शीर्षक का पाठ सुनिए। आपको श्री गजानन के सामने बैठकर पाठ करने जितना ही फल अवश्य मिलेगा। मैं गणेश जी से आपके लिए जरूर प्रार्थना करूंगी। श्री गणेशाय नमः।